आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत् तदिह मन्थरमीक्षणार्थम् मन्दालसं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशं निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः गीर्देवदेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखर वल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै। दशकं 79 रुक्मिणी हरणम् फलसमेत फलानुगदो भवान् पुरमकाहत भीष्मकमानितः विजसुदं त्वदुभागमवादिनं त्रिदरसा तरसा प्रणनामसा भुवनकान्तमवेक्ष्य भवद्वपुर्नृपसुतस्य निशम्य च चेष्टितं विपुलघेदजुषां पुरवासिनां सरुदितैरुदितैरकमन्निसाः तदनु वन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणबासुरा निरगमद्भवतर्भितजीविता स्वपुरतः
पुरतः सबडावृताः कुलवधूभिरुपेत्य कुमारिका गिरिसुधां परिपूज्य च सादरं मुहुरया च तत्पदपङ्कजे निपतिता पतितां तव केवलम् समवलोककुतूहलसङ्कुले नृपकुलेर्वृतं त्वयि च स्थिते नृपसुधा निरगाद्गिरिजालयात् सुरुचिरं रुचिरं चिततिङ्मुखाः भुवनमोहनरूपरुचा तदा विवसिता किल राजकदम्बया त्वमपि देवकटाक्षविमोक्षणैः प्रमदया मदयां च कृशे मनाक् क्वनु गमिष्यसि चन्द्रमुखीति तां तसरसमेद्य करेण हरन् क्षणात् समतिरोप्य रथं त्वमपाहृता भुवि तदो वितदो निनदोद्विषाम् क्वनु कदः पशुपालयिति क्रुद्धा कृतरणा यदुपिश्च जितारुपाः न तु भवानुत चाल्य तथैरहो